सहस्त्रयेरुषा वरुजः सहस्राक्षः सहस्रपातो स भूमिन्विश्वतो व्रत्वा अच्छदिष्टदशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भूतम् यच्छ भव्यम् उतामृतत्वस्येष्यानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुञ्जपूरुषः पादास्य विष्टभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वा उदयित्पुरुषः पादास्य भवात् पुनः तदा विष्णुन्यक्रामत हसनानसनयभिः तस्मात् विराडजायत विराजो अधिपूर्जः स जातो वक्षरिच्छत पश्चाद्भूमदोत्परः यत्कुरिशेन विशा देवायज्ञमतन्मद वसन्तो वस्यासि राज्यो ग्रीष्मद्मः शरद्भिः सप्ताश्च संवृदेः अदोपाधो पूजयामि ॐ गन्धद्वारां तुरादर्शां नित्यपुष्टां गणेशने ईश्वरीगं सर्वभूतानां ॐ गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशनें ईश्वरीगं सर्वभूतानां तामिहोपक्वे स्त्रियं विदो महादेवताभ्यो नमो नमः पुष्पै पूजयामि श्रीमन्महाश्री मातापितदेवताभ्यो महादेवताभ्यो नमो नमः श्री परमेश्वर देवताभ्यो नमो नमः ज्ञानकन्देषु समितः आग्रे सर्वदेवानां धूपोऽयं प्रतिगृहीतां स्मः मातापिता पादौ देवताभ्यो नमो नमः परिमलधूपमाग्रापयामि घन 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 घण्टाद्रावयामि श्रीमन्महाश्री मातापितदेवताभ्यो नमो नमः ओम सर्वमंगलमांगल्ये शिवे सर्वभारतसाधके शरण्ये त्र्यंबके देवी नारायणी नमोस्ते श्री माता पिता देवताभ्यो नमो नमः आनंद कर्पूर दिव्य मंगल नीराजना संदर्शया